बृहस्पतिरुत्तमदानि शब्दविश्वे देवासोक्तवाच पृथिवीमा तर्मामायि गतिर्मधुमनिष्ये मधुजनिष्ये मधु वक्ष्यामि मधु वदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकुशुश्रूषेण्यां मनुष्येभ्यस्तं मा देवावन्तु शोभायै पितरो नुमदन्तु। ओम शांति शांति शांति। ओम नमस्ते रुद्रवन्द्यवौतोत शिवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदरे नमः। यातैष शिवतमा शिवं बभूवजेतनु शिवाशरव्या यातव तया नो रुद्रमणया याते रुद्र शिवातनो रहोरापापकाशिनी तया न स्तनवाशिन्तमया गिरिशन्ता विचाकशीः यामशुङ्गिरिशन्तस्ते विवर्षस्तवे शिवाङ्गिरितराङ्कुरुमायिगोऽसि पुरुषं जगत शिवेन वचया त्वा गिरिजाक्षावतांसि यदा न सर्वमि जगदयक्ष्मकसुमनासुर अद्य भोजनविवक्ता प्रथमो देव्योपचक अयि शर्वाण्यं मयन्दर्वाचयातु धान्यः अजव्यस्ताप्रो अरुण उदव पुरुषमङ्गला ये च मागरुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशाखेडैमे असव्योपसर्पति नीलग्रीवो विलोहिता उदयनं गोपादृशन्नदृशन्नुधार्या उदयनं विश्वाभूतानि सदृष्टो मृडयादिना नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेणुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो क्रन्दमः प्रमुञ्च धनवनस्तमोभियोरार्त्नियोर्जां याश्चते हस्तैषव परादा भगोवपा अवदत्त धनुस्वग सहस्राक्षते शिरे निशीरशल्यानां मुखाशो न सुमना भुवा विज्यन्धनुकपर्दनो विशल्यो बाणवगौता अनेशन्दस्येष बाबुरस्य निषङ्गति याते हेतिर्मे दुष्टमहस्ते बभूवते धनु तयास्मान् विशदस्समो यक्ष्मया परिभुजा नमस्ते अश्वायुधायाना तथा दृष्णवे उभाभ्यामुत्तरे नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् मृणक्तु विश्वतः अथो यैषुधिस्तवारे अस्मन्निदेहितम्। नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय त्रिशेमते पथीनां पतये नमो नमो बब्लुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्यो हेते जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्तुताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिना व्याधिनीनां पतये नमो नमः खगुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिणे श्रीमस्कराणां पतये नमो नमो वञ्चरे परिवञ्चते स्थायूनां पतये नमो नमो निजैर्वे परिचरायारण्यानां पतये नमो नमः सृगाविद्भोजिगाघो जद्भ्यो मुष्टदां पतये नमो नमः सिमद्भ्यो नक्तञ्चरद्भ्यो प्रकृन्दानां पतये नमो नमः उष्णीषिणे गिरिजराय कुलञ्जानां पतये नमो नमः इषुमद्भ्यो धनवाभिभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमो अस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्यो जाग्रद्भ्यश्च वो नमो नमः शिष्टद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यश्च भावदिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपदिभ्यश्च वो नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उग्णाभ्यस्तृगहतिभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो उरातेभ्यो उरातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्व्याकुल्यकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यस्तेनानिभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमो इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय नमः कवर्धने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विविष्टाय च नमो भीषुषमाय च क्षुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च अतिराय च नमः शीघ्रियाय च हिभ्याय च नमो उर्माय च वस्मन्नाय च नमः श्रोतशाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो
वन्द्ये च कक्षाय च नमः श्रवाय च प्रतिश्रवा च नमः आशुषेणाय च आशुरथाय च नमः शूराय च विभिन्दते च नमो वर्मिणे च वरूतिने च नमो बिल्बिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो धृष्णवे च प्रपुरुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च श्रुतिमते च नमः श्रीघ्नेशवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वत्याय च नमः काट्याय च निप्याय च नमः सूद्याय च धरस्याय च नमो नाद्याय च वैशन्ताय च नमः गुप्याय च वट्याय च नमो वर्जाय च वर्जाय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः स्थाम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च नीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः तार्याय च लाद्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः केकशिलाय च क्षयणाय च नमः कवर्धनाय च पुलस्ताय च नमः घोषाय च गुह्याय च नमः धर्व्याय च गैयाय च नमः काट्याय च गुहरेष्टाय च नमो हृदयाय च नमः स्पाय च नमः पाकसव्याय च रहस्याय च नमः शुष्काय च हरित्याय च नमो लोप्याय च लोप्याय च नमः ऊर्माय च सूर्माय च नमः वर्णाय च वर्णहृदयाय च नमो पुरुमाणाय च भिघ्नते च नमः अखिते च प्रखिते च नमो किर्केभ्यो देवानागृतेभ्यो नमो विक्षिणकेभ्यो नमो विचिणकेभ्यो नमः अनिततेभ्यो नमः अमिवत्केभ्यः अन्नदस्पते दरिद्रन्नीललोहिता येषां पुरुषाणाम् येषां पशूनां मा वेरमारो मो येषां किञ्च नाम मतो याते रुद्रशिवा तनु शिवा विश्वा वेचजी शिवा रुद्रस्य वेशजी तया नो मृडजीवसे इमा रुद्राय तवसे कपर्तिने कयद्वीराय प्रवरामे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरां मृडानो रुद्रोतनो मयस्पदे कयद्वीराय नमसा विधेमते यच्चञ्जयो शमनुराजये पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानो उक्षन्दमुतमानो उक्षितां मानो वदेः पितरं मोत मातरं प्रियामानुस्तनुवो रुद्ररीशः मानस्तोकेतनये मान आजुषिमानो गोषुमानो अश्वेशुरीरिषः वीरान्मानो रुद्रपामितो वधीरहविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषग्ने क्षयद्वीराय सुम्नमस्मे ते अस्तु रक्षा च नो अधिजदेव ब्रूयदा च न शर्म यच्छद्विवराः तुयश्रुतङ्गर्तसदयुवान् मृगन्न भीममुपहत्नुमुग्रां मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धु सेनाः परिणो रुद्रस्य हेतिरवृणक्तु परित्वेषस्य दुर्मतिरघायुः अवस्थिरामगवद्व्यस्तनुष्वमीडवस्तूकायतनयाय मृडया मीडुष्टमशिवतमशिवो न सुमना भव परमे वृक्षायुधं निधाय कृत्तिं वसानाचरपि नाकं बिभ्रदागै विकिरितविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगहेतयोऽन्यमस्मन्निव बन्धु ताः सहस्राणि सहस्रधा बाहोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषागो सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यर्णवेन्दरिक्षे भवादि नीलग्रीवा श्रीघण्टा शर्वादा क्षमाचराः नीलग्रीवा श्रीघण्टादिवग रुद्रा उपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विषयासक्तवर्तिनः ये अन्येषु विद्यन्ति पात्रेषु वितो जनानो ये पथाम्बति रक्षयैलवृधाय विदा ये तीर्थानि प्रचरन्ति ऋगावन्तो निषङ्गिणः ये एतावन्तस्य भूयागोश्च दिशो रुद्रा वितस्तिरे तेषागो सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्या येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिष वस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशो दीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं दिष्मो यश्च नो द्वेषरम्भोजम्भे दरामि ओम मग्ना विष्णु सजोष सेमावर्धन्तु वाङ्गिरः द्युनेर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे व्यानश्च मे सुश्च मे चित्तञ्च माधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च ओजश्च मे सहश्च माजुश्च मे
जरा च म आत्मा च मे तनु च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परुगोच च मे शरीराणि च मे ज्येष्ठञ्जमाधिपत्यञ्ज मे मन्नुश्च मे भामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रागुया च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वशश्च मे द्विश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिशमानञ्च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपदञ्च मे वृद्धञ्च मे वृत्तिश्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे ॐ शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे सौविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे क्षीरञ्च मे लयश्च मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सुषा च मे सुदिनञ्च मे